व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्बलानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशात्। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पञ्चमाध्यायस्य प्रथमपादस्य द्वितीयाह्निकस्य तस्य भावस्तोत्रो इति सूत्रस्य व्याख्यानं प्रचलति। पूर्वदिने यद्वा सर्वे भावाः स्वेन भावेन भवन्ति स तेषां भावः तदभिधाने इति वार्तिकं व्याख्यातमासीत्। तत्र अत्र कथितं वर्तते येन सर्वे भावाः स्वेन भावेन भवन्ति। सर्वे भावाः शब्दाः भवन्तीति भावः शब्दः इति अत्र कथितं वर्तते कैयटेन। अत्र भावशब्देन शब्दाः गृह्यन्ते। स्वेन भावेन भवन्ति, स्वेन अर्थेन भवन्ति। सर्वे भावाः शब्दाः स्वेन भावेन स्वेन अर्थेन भवन्ति इति एतस्य अर्थः कैयटेनापि महाभाष्यकारेणापि कृतः। एकेन शब्दः निर्दिश्यते, द्वाभ्याम् अर्थः इति भाष्यकारः अत्र कथितवान् आसीत्। तो सर्वे शब्दाः स्वेन अर्थेन भवन्ति स तेषाम् अर्थः इति तात्पर्यं भवति। यद्वा सर्वे भावाः स्वेन भावेन भवन्ति स तेषां भावः तदभिधाने। तदभिधाने शब्दस्य अर्थाभिधाने तेषां शब्दानाम् अर्थः एव भावः भवति इति प्रतिपादितमासीत्। तो तदभिधाने तोतलो प्रत्ययो भवतः इत्येवं रूपेण वार्तिकदृष्ट्या व्याख्यानं जातम्। अन्यत्र एवं नास्ति। भाष्यकारः कथयति नैवम् अन्यत्र भवति। नहि तेन रक्तं रागात् इत्यत्र शब्देन रक्ते प्रत्ययः भवन्ति। रक्ते तत्र प्रत्ययः न भवन्ति। किं भवति अत्र इत्यत्र शब्देन रक्ते प्रत्ययः नोत्पद्यन्ते अपि तु शब्दे असम्भवात् अर्थेन रक्ते, माने रक्ते अर्थे विद्यमानाः ये शब्दाः तेभ्यः प्रत्ययः भविष्यन्ति इति रूपेण प्रतिपादितमासीत्। अत्र यः भाष्यकार तत्र कथयति तत्र भाष्यकारः द्वाभ्याम् अर्थः एकेन शब्दः प्रतिनिर्दिश्यते, द्वाभ्याम् अर्थः निर्दिश्यते। तो द्वाभ्याम् अर्थः निर्दिश्यते किं तात्पर्यं वर्तते? तत्र द्वाभ्याम् अर्थः निर्दिश्यते एतस्य तात्पर्यं वदति कैयटः स च द्विविधः वाच्यप्रवृत्तिनिमित्तरूपः। वाच्यरूपः प्रवृत्तिनिमित्तरूपः अर्थः द्वाभ्याम् उत्पद्यते। अत्र अभिधानशब्दः यः वर्तते तत्र करणे अर्थे अभिधीयते अनेति अभिधानम् अर्थः। अत्र शुक्लस्य भावः शुक्लत्वं शुक्लशब्दस्य गुणे वर्तमानस्य भावः गुणसमवायि सामान्यं भवति। तस्मात् हि निमित्तात् तत्र शुक्लशब्दः स्वस्मिन् अर्थे अर्थात् अत्र गुणलक्षणं भवति। गुणस्य गुणकथनं करोति अर्थात् तत्र गुणत्वधर्मं कथयति। यदा द्रव्ये वर्तमानः शुक्लशब्दः भवति तर्हि शुक्लत्वं नाम शुक्लगुणः इति भवति, अर्थात् गुणं कथयति। एवमेव गुणशब्दः द्रव्यवाचकः वर्तते। द्रव्ये वर्तमानः तत्र गोत्वम् इत्युक्ते जातिं कथयति। तत्र त्वल्पदार्थः जातिः भवति। राजपुरुष शब्दस्य सम्बन्धः भवति इति पूर्वमेव उपादितमासीत्। अत्र यद् तत्र भाष्यकारः कथयति अत्र स्वेन अर्थेन भवन्ति तेषां सर्वे शब्दाः स्वेन अर्थेन भवन्ति। अत्र स्वेन अर्थेन इत्यस्य किं तात्पर्यं? तो शब्दानां स्वार्थः भवति वाच्यः, तो वाच्यार्थेन भवन्ति इत्यर्थः इति तस्य तात्पर्यम् आयाति।
तत्र वाचकत्वेन प्रवर्तन्ते इत्यर्थः। एवमेव वाच्यार्थः शब्द भवने करणत्वेन विवक्षितः। शब्द भवने शब्द सत्ता विषये अर्थ प्रत्यनाय शब्द प्रयोगात् भवति अर्थस्य करणत्वम्। यतो हि पूर्वम् अर्थस्य विवक्षा भवति तदा तस्य अर्थस्य वाचकत्वेन शब्दस्य उच्चारणं भवति। अतएव उभयोः वाच्यवाचक भाव संबंधः खंडोपाधि रूपः वर्तते। स एव शक्ति पदार्थः। तो अत्र यत्तदोद नित्याभिसंबंधस्य संबंधात् यस्मात् इत्यपेक्षे इति कैयटः तस्य व्याख्यानं कृतवान्। अग्रे यद् भाष्यस्य कथनं वर्तते शब्दे असंभवात् अर्थेन रक्ते प्रत्ययाः भविष्यन्ति। एतस्य किं तात्पर्यं वर्तते? अत्र कैयटः एतस्य तात्पर्यं वदति, तथैव नागेशभट्टः अपि एतस्य तात्पर्यं प्रकाशयति। तत्र कैयटः कथयति शब्दे असंभवात् इति प्रतीकमादाय शब्द संबंधित्वं प्रत्ययार्थस्य न उपपद्यते। शब्द संबंधित्वं प्रकृत्यर्थस्यैव उपपद्यते न तु प्रत्ययार्थस्य। कषायादि शब्देन रागाद्य संभवात्, यतो हि काषायादि शब्देन तत्र रागस्य ज्ञानं न भवति। ततः शब्दार्थ संबंधित्वं प्रत्ययार्थस्य आश्रियते। अतः अत्र प्रत्ययार्थ संबंधित्वं। काषायेन रक्तं वस्त्रं, तो काषायेन रक्तम् इति उक्ते अत्र कषाय शब्देन कस्यापि रक्तता न भवति। कषायवाच्यः यः अर्थः, कषाय रङ्गः, तेन वस्त्रं रक्तं भवति। अतः अत्र कषाय शब्देन कषाय शब्दस्य अर्थः ज्ञानो न भवति, अपितु अत्र कषायस्य अर्थस्य ज्ञानम्, अर्थात् अत्र शब्दार्थस्य तात्पर्यम् आयाति। अतएव अत्र कथयति शब्द संबंधित्वं प्रत्ययार्थस्य न उपपद्यते। कषायादि शब्देन रागाद्य संभवात्, तथा शब्दार्थ संबंधित्वं प्रत्ययार्थस्य आश्रियते। अर्थात् प्रत्ययार्थः शब्दार्थ संबंधः एवं रूपेण तस्य आचरणं क्रियते। इह तु शब्दस्य तदर्थस्य इव भाव संबंध संभवात् तद्वाचनी कामचारात् प्रकृतिः आश्रियते। यतो हि प्रकृतिरेव तस्य अर्थस्य वाचिका भवति। यथा शुक्लस्य द्रव्यस्य गुणः भावः तद्वशाद्धि शुक्लं द्रव्यं भवति। शुक्लस्य द्रव्यस्य गुणः भावः कः भवति? शुक्लः वर्णः, तद्वशाद् अत्र शुक्लं द्रव्यं भवति। गोत्र संबंधाच्च गौः द्रव्यं भवति। एवं शुक्ल शब्दस्यापि द्रव्ये वर्तमानस्य तस्य भावः गुणः भवति। अतः शुक्लस्य वस्त्रस्य भावः शुक्लत्वं यदुच्यते तेन शुक्लत्वेन शुक्लगुणः तस्य ग्रहणं भवति इति तात्पर्यम्। तद्वशात् तस्य द्रव्ये वर्तमानात् गोत्व शब्दाच्च गो शब्दस्य यथा जाति ग्रहणं भवति एवं सर्वत्र तत्र ज्ञातव्यं वर्तते। नानात्वं यौपद्यम् इत्यादौ पूर्वत्र लक्षणे नाना भूतार्थाभिधायिनः युगपद्भूतार्थाभिधायिनश्च द्रव्य धर्मे असहभावे युगोद्भावे च प्रत्ययः। यथा नानात्वं, तो नानात्वम् इत्यनेन एवं युगपदत्वं यौगपद्यम् इत्यादौ पूर्वत्र लक्षणे नाना भूतार्थाभिधायिनः युगपद भूतार्थाभिधायिनश्च अत्र ये शब्दाः सन्ति तत्र द्रव्यधर्माः सन्ति, तर्हि तत्र नाना भूतार्थाभिधायिनः द्रव्यधर्मे असहभावे द्रव्यधर्मे युगपद भूतार्थाभिधायिनः युगपद भावे द्रव्यधर्मे अत्र प्रत्ययः भवति। अतः नानात्वं नाम
नानात्वम् इत्यस्य क्या कः अर्थः भवति तत्र नानार्थाभूधायि नानाभूतार्थाभिधायि असहभावः द्रव्यम् एवमेव युगपद्भूतार्थाभिधायिनः युगपद्भावे प्रत्ययः भवति तेन युगपद्धर्मः द्रव्यधर्मः युगपद्भावः एव भवति उत्तरत्र शब्दाभिधायिभ्यां पूर्वोक्तः पूर्वोक्ते एव भावे प्रत्ययः भवति एवं रूपेण एतस्य व्याख्यानम् अत्र अनेन कैयटेन विहितं वर्तते। अत्र नागेशभट्टः यद् विचारयति तत्रापि ध्यानं देयं वर्तते। यतोहि अत्र एतस्मिन् सूत्रे यः विचारः यादृशः वर्तते भाष्ये तु वर्तते एव, किन्तु भाष्यापेक्षया कैयटग्रन्थे एवं नागेशग्रन्थे च अतीव सूक्ष्मविचारः वर्तते। अत्र यथा यत् कैयटस्य कथनं वर्तते अत्र यथा हि इति कैयटग्रन्थस्य प्रतीकमादाय अत्र नागेशः वदति तत्र एवं वर्तते यथा अत्र लिखितं वर्तते यथा हि शुक्लस्य द्रव्यस्य गुणः भावः तद्वशादि शुक्लं द्रव्यं भवति अतः शुक्लस्य द्रव्यस्य भावः कः अत्र शुक्लगुणः इति तत्र कैयटेन उक्तमस्ति। तद्विषये अत्र वदति यथा हि गुणादेर्द्रव्यभावत्वं तद्वृत्तिधर्मत्वात् गुणादेर यदा गुणः गुणवाचकः शब्दः द्रव्यं वक्ति यथा शुक्लः पटः शुक्लं वस्त्रं शुक्लः घटः तद् शुक्लः घटः इत्यत्र शुक्लशब्दात् यदा भावे प्रत्ययः क्रियते त्वप्रत्ययः अथवा श्ये प्रत्ययः शौक्ल्यं शुक्लत्वं शुक्लता अत्र तेन प्रत्ययेन कः अर्थः अत्र गम्यते तदा उच्यते गुणः शुक्लस्य भावः शुक्लत्वं नाम शुक्लगुणः। एवमेव यः द्रव्यवाचकशब्दः वर्तते भिन्नः शब्दः वर्तते यथा घटः अत्र घटत्वं नाम घटत्वजातिः। एवं यः समस्तशब्दः वर्तते तत्र सम्बन्धः भाष्यते यथा राजपुरुष इति शब्दः राजपुरुषस्य भाव राजपुरुषत्वम् इत्युक्ते राजपुरुषसम्बन्धः एवम् अत्र भावप्रत्ययः भवति इति विषयमादाय यत्र वक्ति नागेशः गुणादिर्द्रव्यभावत्वं तद्वृत्तिधर्मत्वात् तद्वशात् गुणवशात् तद्द्रव्यं शुक्लं तद्व्यपदेशवत् अर्थात् शुक्ल एव तस्य व्यपदेशः व्यवहारः भवति। एवं गोत्वसम्बन्धात् द्रव्यं गौः तद्व्यपदेशवत् अत्र गोत्वसम्बन्धात् द्रव्यं तत्र गोनिष्ठा या जातिः स अत्र त्वपदार्थः अर्थात् भावपदार्थः। अत्र परेतु इत्यादिना किंचित नूतनं वक्ति नागेशः सः कथयति संज्ञा शब्दे प्रवृत्ति निमित्तानंगीकारेपि प्रत्ययोपादानाय इदम् ये संज्ञावाचक शब्दाः सन्ति यथा देवदत्तादि तत्र संज्ञा शब्दे प्रवृत्ति निमित्त अनंगीकारेपि प्रवृत्ति निमित्तस्य तत्र अंगीकारोपि चेन्न भवति तदापि अत्र उच्यते यत् प्रत्ययोपपादनाय इदम् प्रत्योपादनाय तत्र प्रत्योपादनाय देवदत्तत्वं नाम देवदत्त व्यक्तित्वम् अर्थात् देवदत्त व्यक्तिविशेषः हि देवदत्तत्वं नाम भवति। एवमेव तत्र प्रवृत्ति उपादानाय इदम् इति उच्यते। अयं भावः शब्दस्य यः अर्थः वाच्य प्रवृत्ति निमित्तान्यतर रूपः तद्वाचकत्वं प्रत्ययस्य
इति कथयति। यतोहि अत्र पूर्वमेव उक्तं शब्दस्य यः अर्थः सः वाच्यः भवति, प्रवृत्तिनिमित्तरूपः भवति। तो ये प्रवृत्तिनिमित्तं रूपम् अर्थं नाङ्गीकुर्वन्ति तेषां मतेपि वाच्यः अर्थः वर्तते। किंतु शब्दस्य यः अर्थः वाच्यरूपः प्रवृत्तिनिमित्तरूपो वा अर्थः तत् वाच्यप्रवृत्तिनिमित्तान्यतररूपः यः अर्थः तद्वाचकत्वं प्रत्ययस्य वर्तते। यथा घटत्वम् इत्यादौ जात्यादिरूपं प्रवृत्तिनिमित्तं तदर्थः। एवं डित्थत्वम् इत्यादौ तु अन्यस्य असंभवात् विशेषभूतः अर्थः एव अत्र त्वपदार्थः वर्तते। एवं च डित्थ डित्थत्व शब्दयोः पर्यायता भवति। ईदृशे स्थले एव प्रकृतिः शब्दपरा। तात्पर्यं किम् एतस्य? यस्य शब्दस्य बाह्यार्थः तादृशरूपेण प्रसिद्धः नास्ति तत्र त्वपदार्थः तत्प्रकृतित्वमेव भवति इति तात्पर्यं वर्तते। यदा अत्र डित्थ इति शब्दे कथितं वर्तते, डित्थ शब्दे त्वपदार्थः प्रकृतिरेव भवति। ईदृशस्थले प्रकृतिः शब्दपरा त्वस्य साधुत्वाय कल्पते। डित्थत्वं नाम डित्थ प्रकृतित्वम्। अत्र त्व शब्दो प्रत्ययस्य साधुत्वार्थम् एतत् स्वीक्रियते इत्यर्थः। ईदृशे स्थले प्रकृतिः शब्दपरा भवति, त्व प्रत्ययस्य साधुत्वाय कल्पते। एवं च कुत्वम् इत्यादेः कवर्गः यदा चौकु तत्र कुत्वं भवति वयं कथयामः। तत्र यदा तत्र प्रक्रिया या ज्ञानं कुर्मः तदा अत्र कुत्वं केन भवति? चौकु इति कुत्वं भवति। कुत्वं नाम कवर्गः भवति। अतएव अत्र एवं च कुत्वम् इत्यादेः कवर्गः इत्यादिरेव अर्थः। तत्र कुत्वं कस्मान्न भवति? इत्यादौ कुत्व शब्दार्थ कुशब्दस्य प्राप्त्यभावात्। अत्र कुशब्दस्य प्राप्तिः न भवितुमर्हति, यतोहि तेन प्रयोगसिद्धिरेव न स्यात्। कुशब्दस्य अर्थः अपितु कु इति संज्ञा वर्तते यस्य। कु इति संज्ञा कस्य वर्तते? कवर्गस्य वर्तते। केन कृता वर्तते सा संज्ञा? अणुदिसवर्णश्चाप्रत्यय इति सूत्रेण कृता वर्तते सा संज्ञा। तो प्राप्तभावात् स्वार्थाश्रये लक्षणा आश्रयणीया स्यात्। कुशब्दस्य प्राप्तभावात् तस्य कुशब्दस्य स्वार्थाश्रये अर्थात तस्य शब्दार्थे कवर्गे तत्र लक्षणा आश्रयणीया स्यात्। लक्षणा आश्रयते यद्यपि तत्र लक्षणायाः आश्रयणस्य आवश्यकता नास्ति। कुशब्द बोध्यता कवर्गे भवति, अत्र कुत्वं भवति इत्यर्थः कवर्गः भवति इति एव ज्ञायते। किञ्च एवं डित्थत्वम् इत्यादौ प्रकृतिप्रत्ययार्थयोर्भेदाभावः। अत्र प्रकृतिः अन्यः प्रत्यार्थः अन्यः इति नास्ति। या प्रकृतिः या प्रकृत्यर्थः यः प्रकृतिः वर्तते स एव प्रत्यार्थोऽपि वर्तते। किञ्च सर्वत्र प्रकृतेः लक्षणायां न मानम्। यदा इत्थमुच्यते तत्र प्रत्यार्थ प्रकृति विषये लक्षणा क्रियते तदपि उचितं नास्ति। कथमिति चेत् सर्वत्र प्रकृते लक्षणायां किमपि प्रमाणं नास्ति। प्रमाणं विना स्वेच्छया तत्कल्पनम् अनुचितम् इत्यर्थः। यतोहि शास्त्रसम्बद्धा एव कल्पना करणीया। शास्त्र विरहिता कल्पना, शास्त्रासंबद्धा परिकल्पना तत्र प्रामाणिकी न भवति। तस्मात् हेतोः तादृशी कल्पना विना करणीया। एव शास्त्रकाराः ये कल्पयन्ति तत्र शास्त्रानुकूलमेव कल्पयन्ति, अन्यथा तेषामपि कल्पनं तत्र व्यर्थं स्यात्, अप्रामाणिकं स्यात्। अतएव बहुत्र एवं तत्र कथितमपि वर्तते शास्त्रेषु। एवं भवितुमर्हति, किन्तु अनेन सिद्धान्तहानिः, परम्परायाः हानिः, भाष्यविरुद्धं वर्तते। एवं भाष्यविरुद्धं वर्तते,
शास्त्र विरुद्धं वर्तते, असंबद्धं वर्तते इत्यस्य कथनस्य आशयः एव अस्ति। एवं भूता कल्पना तत्र नोचिता न प्रामाणिकी वर्तते तस्य तात्पर्यम् आयाति। अग्रे तावत् नागेशः कथयति अत्र शब्दे असंभवात् इत्यादेः अयम् अर्थः। शब्दे असंभवात् अर्थात् रक्त अत्र यः भाष्यकारः कथितवान् अत्र शब्दे असंभवात् अर्थेन रक्ते प्रत्ययः भविष्यति इति भाष्यपङ्क्तेः तात्पर्यं वदति अत्र नागेशः। यथा तत्र शब्दे असंभवात् अर्थेन रक्ते प्रत्ययः तथैव एतद् विषये डित्वादौ अर्थस्य भावे असंभवात् प्रकृते शब्दपरत्वं कृत्वा अर्थे वाच्य एव भाव प्रत्ययः संभवे तु अर्थपरायः प्रकृते शब्दबोध प्रवृत्ति निमित्ते प्रत्ययः इत्याह। अर्थात शब्दबोध तत्र शब्दबोध्य प्रवृत्ति निमित्तं यत् वर्तते तत्र डित्थ इति शब्दे डित्थ शब्दबोध प्रवृत्ति निमित्तं किमस्ति? डित्थानुपूर्वी डित्थ शब्दत्वं तस्यैव ज्ञानं क्रियते तत्रैव प्रत्ययः। गुणसमुदायस्य द्रव्यत्वेपि यद्यपि गुणसमुदाय द्रव्य इति कथितं वर्तते गुणसमुदायस्य द्रव्यत्वेपि तत्तच्छब्दस्वभावात् कश्चित् गुणः कश्चित् प्रकारः इतरे विशेष्याः इति निमित्तत्वरूपसम्बन्धस्य न हानिः। यद्यपि गुणसमुदायो द्रव्यं गुणाश्रयो द्रव्यं गुणसमुदाय द्रव्यं गुणसमुदायाश्रयः तद्द्रव्यं वर्तते। गुणसमुदायस्य द्रव्यत्वे तत्तच्छब्दस्वभावात् कश्चित् गुणः गुणवाचकः कश्चित् प्रकारत्वेन विशेषणत्वेन स्वीकृतः भवति इतरे विशेष्याः भवन्ति। तेव निमित्तत्वरूपसम्बन्धस्य अर्थात् सम्बन्धः निमित्तत्वमादाय सम्बन्धः भवति निमित्तत्वरूपसम्बन्धस्य इतरे विशेष इति निमित्तत्वरूपसम्बन्धस्य सत्त्वात् तत्र हानिर्नास्ति। एवं कैकेटस्य व्याख्यानं नागेशस्य व्याख्यानं वर्तते। अग्रे तावत् भाष्यकारः तद्विषये विचारयति तर्हि अन्यतरत् कर्तव्यम् इत्युक्ते यस्य गुणस्य भावात् अथवा सर्वे भावाः वा इति यः विषयः अत्र समाहितः तत्र उभयोः कस्यचित् एकं करणीयम्। अन्यतरत् कर्तव्यं नाम उभयोः कस्यचित् एकस्य कर्तव्यता उचिता वर्तते तदा उच्यते सूत्रं च भिद्यते। अत्र उच्यते यथा न्यासमेव सूत्रमस्ति सूत्रस्य स्वरूपे परिवर्तनं मास्तु इत्यर्थः। यथा न्यासः तात्पर्यं ननु चोक्तं तस्य भावः इत्यभिप्रायादिषु अतिप्रसंगः। तस्य भाव इत्युक्ते अत्र भाव इति पदेन यथा भावस्य ज्ञानं तथा हि अभिप्रायस्यापि ज्ञानं भवति। तर्हि अभिप्राये अतिप्रसंगः स्यात्। एतद्विषये तर्हि अन्यतरत् इति भाष्यप्रतीकमादाय अत्र नागेशः अपि किञ्चित् कथयति। कु आदिपदानां ककारादिवृत्तिधर्मान् कत्वादीन् उपलक्षणीकृत्य यः शुक्लवासाः स देवदत्तः इत्यादौ इव शक्तिग्रहः बोध्यः। यः शुक्लवासः स देवदत्तः इत्यत्र यथा अत्र शक्तिबोधः भवति एवं कूप आदि पदार्थानां ककारवृत्तिधर्मान् कत्वादीन् उपलक्षणीकृत्य अत्र कुत्वम् अर्थात् कु इति शब्देभ्यः अत्र भाव प्रत्ययः अर्थात् त्वत्वल् प्रत्ययः भवति इति एतं व्याख्यानम् अत्र कृतवान्। अत्र या शंका अत्र उत्थापिता
भाष्यकारेण तस्य भावः इत्यत्र भाव इति पदेन कदाचित् अभिप्रायस्यापि ग्रहणं स्यात् तेन अभिप्राय विषयेपि अत्र त्वतल इति एतौ प्रत्ययौ भवतः तदा उच्यते उक्तं वा। किमुक्तम्? अनभिधानात् अनभिधानात् अभिप्रायादिषु उत्पत्तिर्न भविष्यति। यतो हि अभिप्रायम् अर्थम् आदाय क्वचिदपि भाव प्रत्ययानां त्वत्पलादीनां प्रयोगः न कुत्रापि दृश्यते। एतदेव अनभिधानम्। अभिधानं नाम तत्र आप्त प्रयुक्त शब्दत्वम्, अर्थ विशेषे आप्त प्रयुक्त शब्दत्वम्। तो यत्र आप्तानाम् अर्थ विशेषे तत्शब्दस्य प्रयोगः वर्तते तर्हि सः शब्दः तस्मिन् अर्थे प्रामाणिकः भवति, अभिहितः भवति। यस्य शब्दस्य तादृश अर्थ विशेषे क्वचिदपि प्रयोगः तत्र एतैः आप्तैः आचार्यैः नैव कृतः वर्तते, तस्य अनभिधानमेव तत्र निश्चीयते इति भाष्यकारस्य कथनं वर्तते। अनभिधान इति विषयेपि तत्र कैयटस्य कथनं वर्तते। न हि गोत्वम् अश्वत्वम् इत्यादौ उक्ते अभिप्रायात् अवगम्यते किन्तु जात्यादि। अर्थात गोत्वम् अश्वत्वम् इत्युक्ते अभिप्रायस्य ज्ञानं न भवति, अपि तु जात्यादीनामेव ज्ञानं भवति। तत्र भवति अनेन कारणसाधनेन घयन्तेन भावशब्देन जात्यादिके उच्यमाने वाच्य संबंधिने शब्द संबंधे च पूर्वोक्त न्याय द्रव्यवाचिनः शब्दादयः न शुक्लादे त्वतलादयः स्थितम् इत्येवं रूपेण अत्र न कैयटः एतस्य व्याख्यानं विदधाति। अग्रे भाष्यकारः कथयति त्वतलभ्यां नय समासः पूर्ववृत्तिसिद्धं त्वतलोः स्वरसिद्ध्यर्थम्। त्वतलभ्यां नय समासः भवति पूर्ववृत्तिनिषेधेन। त्वतल शब्द अत्र त्वतलभ्याम् अत्र नय समासः भवति पूर्ववृत्तिनिषेधेन। किं प्रयोजनं वर्तते अत्र त्वतलभ्यां नय समास विधानस्य? तदा उच्यते त्वतलोः स्वरसिद्ध्यर्थम्। त्वतलोः स्वरसिद्ध्यर्थम् अत्र समासः आश्रयणीयः। त्वतलोः स्वरसिद्धिर्यथा स्यात्। तो अत्र स्वर विधानार्थम् अत्र समासः अंगीकरणीयः। अत्र त्वतलोः अवकाशः भावस्य वचनं प्रतिषेध्यावचनं ब्राह्मणत्वं ब्राह्मणता। त्वतलोः अवकाशः कः भवति? भावस्य वचनं प्रतिषेधस्यावचनं, भावस्य वचनं प्रतिषेधस्य अवचनं ब्राह्मणत्वं ब्राह्मणता वर्तते। भावस्य वचनं भवति, प्रतिषेधस्य अवचनं भवति। एवं रूपेण अत्र ब्राह्मणत्वं ब्राह्मणता उच्यते। नय समासस्य अवकाशः प्रतिषेधस्य वचनं भावस्य अवचनं, तेन अब्राह्मणः अवृषलः इति प्रयोगः भवति। अत्रापि तथैव वर्तते, प्रतिषेधस्य वचनं भावस्य अवचनं। त्वतलोः अवकाशः भवति भावस्य वचनं प्रतिषेधस्य अवचनं। एवं अत्र उभयवचने उभयं प्राप्नोति। अर्थात अत्र उभयवचने उभयं प्राप्नोति। अत्र त्वप्रत्ययोऽपि प्राप्नोति, नय समासोऽपि प्राप्नोति। त्वतलभ्यां नय समासः पूर्ववृत्तिनिषेधेन भवति। एतद्विषये अत्र कश्चन अत्र तर्कः उपस्थापितः भगवता भाष्यकारेण। उच्यते नय समासः भवति पूर्ववृत्तिनिषेधेन। अत्र पूर्ववृत्तिनिषेधेन नय समासः भवति।
स तर्हि पूर्वप्रतिषेधः वक्तव्यः। अत्र स तर्हि पूर्वप्रतिषेधः वक्तव्यो वा न वा वक्तव्यः, अर्थात पूर्वप्रतिषेधः समासः करणीयो वा न वा करणीयः। उच्यते न वक्तव्यः। कथं? नात्र त्वतलौ प्राप्नुतः, अत्र त्वतलयोः प्राप्तिरेव नास्ति। तात्पर्यं किमस्ति? भावस्य वचनं प्रतिषेधस्य अवचनम् इति त्वतलोः अर्थः। नए समासस्य अर्थः भवति अत्र प्रतिषेधस्य वचनं भावस्य अवचनं। तेन उभयोः उभयवचने उभयं प्राप्नोति। तत्र अब्राह्मणत्वम् अब्राह्मणता इत्यत्र उभयोः प्राप्तिः स्यात्। तर्हि अत्र उच्यते अत्र नए समासः पूर्वप्रतिषेधेन भवति। स तर्हि पूर्वप्रतिषेधः वक्तव्यः इति प्रश्नः सञ्जातः। तेन पूर्वप्रतिषेधेन अत्र त्वतलौ प्रबाध्य अत्र नए समासः भवति। तेन अब्राह्मणः एवं प्रयोगः जायते अवृषलः इति। भाष्यकारः कथयति न वक्तव्यः न अत्र त्वतलौ प्राप्नुतः। किं कारणं न प्राप्नुतः? असामर्थ्यात्। यतोहि अत्र सति सामर्थ्य अर्थ तद्धित प्रत्ययोपि भवति समासोपि भवति। नात्र त्वतलौ प्राप्नुतः। किं कारणं? असामर्थ्यात्। कथम्? असामर्थ्यं सापेक्षम् असमर्थवत् भवति इति सिद्धान्तः। यत् सापेक्षं वर्तते तत्र असमर्थवत् भवति, असमर्थं भवति इत्यर्थः। यावता ब्राह्मण शब्दः किं करोति? प्रतिषेधम् अपेक्षते। अर्थात ब्राह्मण शब्दस्य प्रतिषेधे अन्वयः प्रतिषेधम् अपेक्षते। नए समासोऽपि तर्हि न प्राप्नोति, तत्रापि सामर्थ्यम्। तर्हि नए समासः अत्र कथं भवति? यदा सापेक्षम् असमर्थवत् भवति इति भवता कथनं वर्तते इति च सिद्धान्तोऽपि वर्तते। तर्हि अत्र ब्राह्मण शब्दः तत्र नयर्थम् अपेक्षते, तर्हि अत्र प्रतिषेधम् अपेक्षते। फलतः अत्र ब्राह्मण शब्देपि अत्र यथा असामर्थ्यात् तत्र त्वतलौ इति प्रत्ययो न भवतः तथैव नए समासोऽपि तर्हि न प्राप्नोति। किं कारणम्? असामर्थ्यादेव। प्रश्नः भवति कथम् असामर्थ्यम्? सापेक्षम् असमर्थं भवति। यावता ब्राह्मण शब्दः भावम् अपेक्षते, अतः अत्र न भविष्यति। प्रधानमत्र तदा ब्राह्मण शब्दः भवति च प्रधानस्य सापेक्षस्यापि समासः। अत्र समाधानं ददाति। अर्थात यह विशेषणवाचकः शब्दः वर्तते चेत् सः अन्यम् अपेक्षते तर्हि सापेक्षं भवति। फलतः तत् समासादिकार्यं न भवति। किन्तु यद् विशेष्यं भवति, विशेष्यं चेत् तत्र अपरं तत्र अपेक्षते तर्हि तत्र समासः भवितुम् अर्हति। अतएव अत्र उच्यते यावता ब्राह्मण शब्दः भावमपेक्षते प्रधानमत्र तदा ब्राह्मण शब्दः भवति च प्रधान सापेक्षस्यापि समासः। अत्र विषये कैयटः कथयति प्रत्ययार्थस्य अप्राधान्यात् ब्राह्मणार्थस्य नैर्थापेक्षत्वात् असामर्थ्यात् अप्रधानस्य सापेक्षत्वे सति रिद्धस्य राजपुरुषः इत्यादौ वृत्त्यभावात् त्वतलोः अप्रसंगः। प्रधानमत्र यथा उक्तमत्र भाष्ये प्रधानमत्र तदा ब्राह्मण शब्दः उत्तर पदार्थ प्रधानत्वात् तत्पुरुषस्य प्रधानत्वम् अत्र वर्तते। तत्र ब्राह्मण शब्दस्य तो राज पुरुषः अभिरूपः इति प्रधान सापेक्षत्वेपि वृत्तिर्भवति। एवं भावोपेक्षमाणस्यापि ब्राह्मणस्य नए समासः भवति प्रधानत्वात् एवं प्रतिपादितम्। एतस्मिन् विषये अत्र भाष्यकारः वदति एवं तर्हि प्रयोजनं नए समासात् अन्यः भाववचनः स्वरोत्तरपदवृत्त्यर्थं
इति वक्ष्यन्ति तत्र व्यवस्थार्थम इदं वक्तव्यम्। नए समासात् अन्यः भाववचनः, नए समासात् भाववचनः भावपदार्थः अन्यः स्वरोत्तर पदवृद्ध्यर्थम इति वक्ष्यति। स्वरोत्तर पदवृद्ध्यर्थम तत्र अग्रे तस्य कथनं भविष्यति, तत्र व्यवस्थार्थम इदं वक्तव्यम्। व्यवस्थार्थम इदं वक्तव्यम्। एतस्य किं तात्पर्यम्? अर्थात न्यायेनैव पूर्वं नए समासे सिद्धे त्वतलभ्याम् इति वचनम् अत्र नियमार्थं भवति। त्वतलोरेव कर्तव्ययोः पूर्वं नए समासः न अन्यत्र भावप्रत्यये। त्वतलोरेव कर्तव्ययोः पूर्वं नए समासः भवति, अन्यत्र भावप्रत्यय विषये नए समासः न भवति। इत्यन्यः भावप्रत्ययः प्राग् भवति, पश्चात् नए समासः इति अत्र तात्पर्यं कैयटः आह। न्यायस्य नियमार्थेन वचनेन बाधनात्, न्यायस्य नियमार्थेन वचनेन बाधनात् ततश्च सतिशिष्टत्वात् अप्रतिमा इत्यादौ नय स्वरः भवति। अशौक्लम इत्यादौ च नयः प्रकृत्यनेकत्वात् उत्तरपद वृद्धि अत्र जायते, पूर्वपद वृद्धि न भवति। यदि पूर्वं नय समासः स्यात् ततः न नय पूर्वात् इति प्रतिषेधात् शयः अप्रसंगात् अशौक्लम इत्यादि न सिद्धे। अर्थात अत्र पूर्वं शय प्रत्ययः अनन्तरं तत्र नय समासः इति अत्र उच्यते। तो एवं रूपेण अत्र एतस्य कथनं वर्तते। अग्रे तत्र वार्तिकं भवति वाच्छन्दसि। वाच्छन्दसि नय समासः वक्तव्यः। छन्दसि विषये नय समासः विकल्पेन वक्तव्यः। निर्वीर्यतां वै यजमान आशास्ते अपशुताम्। निर्वीर्यतां वै यजमान आशास्ते अपशूनाम्। अत्र अपशुतां क्षमताम्, आशास्ते अपशुताम्। तत्र नय समासः विकल्पेन भवति। पशुताम् अपशुताम्, न पशुताम् इति अपशुताम्। अयोनित्वाय, अशिथिलत्वाय, अगोताम् अनपत्यताम्। एवं रूपेण अत्र वदति विकल्पेन नय समासः भवति। भवेदिदं युक्तम् उदाहरणम् अयोनित्वाय अशिथिलत्वाय इति कथनं तु भवितुम् अर्हति, किन्तु इदम् अयुक्तम् अपशुताम् इति तु युक्तं संगतं नास्ति। नहि असौ असमासभावम् आशास्ते। असौ असमासभावं न आशास्ते। किं तर्हि उत्तरपदाभावम् आशास्ते, न पशोर्भावः। अत्र उत्तरपदाभावम् आशास्ते, अत्र समासाभावं न आशास्ते, अपितु उत्तरपदाभावम् आशास्ते। अपशुताम् पशुभिन्नताम् एवं रूपेण तत्र तात्पर्यं भवति। अत्र विषये अग्रे भाष्य तत्र वार्तिक ग्रन्थः वर्तते। नय समासात् अन्यः भाववचनः सोत्तर पदवृद्ध्यर्थम्। अर्थात् अत्र भावे यः प्रत्ययः भवति, भावार्थः यः भवति, सः नय समासात् भिन्नः वर्तते। नय समासात् अन्यः भाववचनः भवति विप्रतिषेधेन। विप्रतिषेधेन भवति, यथा पूर्वमुक्तं पूर्वनिषेधेन अत्रापि तथैव भवति। किं प्रयोजनं? सोत्तर पदवृद्ध्यर्थम। यत्र उत्तरपदस्य तत्र वृद्धि, उत्तरपदस्य आदेः वृद्धिः तथा अशौक्लम् इत्यत्र। स्वरार्थम उत्तरपदवृद्ध्यर्थम। स्वरार्थम उत्तरपदवृद्ध्यर्थम, स्वरात्तर उत्तरपदवृद्ध्यर्थम, स्वरार्थम तावत् अप्रतिमा अप्रतिमा इत्यत्र उत्तरपदवृद्ध्यर्थम तथा अशौक्ल्यम् अकार्षणम्। एवं रूपेण एतस्य तस्य भावस्तुतलो इति सूत्रस्य व्याख्यानं सम्पद्यते। अत्र भूयान् विचारः केवलम् एकेनैव अध्ययनेन एतस्य पूर्णता न भवति। वारं वारं यदा एतस्य सूत्रस्य अध्ययनं स्यात् तदा सम्यक्तया ज्ञानं स्यात्। कुत्र भाव प्रत्ययस्य कः अर्थः, कुत्र कः अर्थः, तत्र समासादौ कः अर्थः,
द्रव्यवाचकस्य कः अर्थः एवमेव तत्र यः केवलं शब्दवाचकः शब्दः वर्तते तत्र भावपदार्थः कः वर्तते यत्र गुणवाचकः शब्दः यदा द्रव्ये भवति तत्र भावपदार्थः कः भवति यदा केवलं गुणस्य वाचकः भवति तदा भावपदार्थः कः भवति एवं रूपेण भूयान् विचारः अत्र विहितः। अतः एतस्य ज्ञानम् अस्माभिः सर्वैः तत्र भूयः करणीयमस्ति इत्येव उक्त्वा विरमामि। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।